बलित्था तद्वपुषेधायि दर्शतम् देवस्य भर्गस्सहासो यतो जनी यदीमुपह्वराते साधाते मतिरुतस्य धेना अनयन्तसस्रुताः पृक्षो वपुःपितुमान्नित्य आशाये द्वितीयमा सप्तशीवासु मातृषु तृतीयामस्य वृषभस्य दोहसे दश प्रमतिं जनयन्त योषाणः निर्यदीं बुध्नान्माहिषस्य वर्पास ईशानासश्यवासाक्रन्ताः सूरयाः यदीमनुप्रदिवो मध्वा आधवे गुहासन्तं मातरिष्वा आमथायति प्रयत्पितुः पारमान्नीयते पर्यापृक्षुधो वीरुधो दंसूरोहति उभायदस्य जनुषैयदिन्वाता आदिद्यविष्ठो अभवद्घृणाशुचिः आदिन्मातृरावीषध्यास्वा शुचिरहिं स्यमान उर्विया विवा आवृधे अनुयत्पूर्वा अरुहत्सनाजुवो निनव्यासीष्ववारासुधावते हरिः ॐ।